अथर्वेदे चतुर्थाष्टके तृतीयोऽध्यायः। प्रयुञ्जते दिव एति ब्रुवाणा मही माता दुहितुर्बोधयन्ति आविवासन्ते युवतिर्मनीषा पितृभ्य आसदनेजोहुवाना अजिरासस्तदप ईयमाना आतस्थिवांसो अमृतस्य नाभिम् अनन्तास उरवो विश्वतस्सीम् परिद्यावा पृथिवीयन्ति पन्थाः उक्षा समुद्रो अरुषः सुपर्णः पूर्वस्य योनिम् पितुराविवेश मध्ये दिवो निहितः पृष्टिरश्मा विचक्रमे रजसस्पात्यन्तौ चत्वार ईम् बिभ्रति क्षेमयन्तो दशगर्भम् चरसे धापयन्ते त्रिधातमः परमा अस्य गावो दिवश्चरन्ति परिसद्यो अन्तान् इदम् वपुर्निवचनञ्जनासश्चरन्ति यन्नद्यस्तस्थुरापाः द्वे यदीम् बिभृतो मातुरन्ये इहेह दाते यम्या आसबन्धो वितन्वते धियो अस्मा अपांसि वस्त्राः पुत्राय मातरो वयन्ति उपप्रक्षे वृषणो मोदमाना दिवस्पथा बद्धो यन्त्यच्छ तदस्तु मित्रा वरुणा तदग्ने संयोरस्मभ्यमिदमस्तु शस्तम् अशीमहि गातमुत प्रतिष्ठान्नमो दिवे बृहते साधनाय कदु प्रियाय धाम्ने मनामहे स्वक्षत्राय स्वयशसे महे वयम् आमेन्यस्य रजसो यदभ्राङ् अपो वृणानाभितनोति मालिनी ता अत्नतवयुनम् वीरवक्षणम् समान्या वृतया विश्वमारजाः अपो अपाचीरपरा अपेजते प्रपूर्वाभिस्तिरते देवयुर्जनाः आग्रावभिरहन्येभिरक्तुभिर्वरिष्ठम् वज्रमादिघर्तिमाजिनी शतम् वायस्य प्रचरन् स्वेदमे संवर्तयन्तो विचवर्तयन्नः तामस्य रीतिम् परशोरिमप्रत्यनीकमख्यम् भुजे अस्य वर्पसः स चायदि पितुमन्तमिव क्षयम् रत्नम् दधाति भरहूतये विशे स जिह्वया चतुरनीकरञ्जते चारुवसा नो वरुणो यतन्नरिम् न यस्य विद्मपुरुषत्वता वयम् यतो भगः सविता दाति वार्यम् देवम् वो अद्य सविता रमेशे भगम् च रत्नम् विभजन्तमायोः आवान्नरा पुरुभुजाववृत्यान् दिवे दिवे चिदश्विना सखीयन् प्रतिप्रयाणमसुरस्य विद्वान् सूक्तैर्देवम् सवितारम् दुवस्य उपब्रुवीत नमसा विजानम् ज्येष्ठम् च रत्नम् विभजन्तमायोः अदत्रयादयते वार्याणि पूषा भगो अदितिर्वस्त उस्रः इन्द्रो विष्णुर्वरुणो मित्रो अग्निरहानि भद्रा जनयन्त तस्माः तन्नो अनर्वासभिता वरोधम् तत्सिन्धव इषयन्तो अनुग्मन् उपयद्वोचे अर्धरस्य होता राजस्यामपतयो वाजरत्नाः प्रये वसुभ्य इव दानमो दुर्ये मित्रे वरुणे सूक्तवाचः अवै त्वभ्वम् कृणुतावरीयो दिवस्पृथिव्योरवसामदेम सूक्तान्ते तृणान्यज्ञावरण्ये बोधकेऽपि वा यत्स्तृणैरध्ययनन्दधीतम् स्तृणानि भवते भव पापी कूपतडागानाम् समुद्रम् गच्छ स्वाहा विश्वो देवस्य नेतुर्मर्तो बुरीतसख्यम् विश्वो राय इषुध्यति द्युम्नम् वृणीत पुष्यसे ते ते देवनेतर्ये चेमाङ्गनुशसे ते राजाते ह्या आपृचे स चेमहि सतथ्यैः अतो नानृनतिथेनतः पत्नीर्दशस्यत आरे विश्वम् पथेष्ठान् विशो युयोतु योयुभिः यत्र बन्धिरभिहितो रुद्रभद्रोण्यः पशुः द्रमणा वीरपस्योर्नाधीरे वसनिता एष ते देवनेतारथस्पतिः शम्रजिः शम्राजेशम् स्वस्तय इषस्तुतो मनामहे देवस्तुतो मनामहे अग्ने सुतस्य पीतये विश्वैरूमेभिरागहि
देवेभिर्हव्यदातये ऋतधीतय आगतसत्यधर्माणो अध्वरम् अग्नेः पिबत जिह्वया विप्रेभिर्विप्रसन्त्यप्रातर्यावभिरागहि देवेभिः सोमपीतये अयम् सोमश्चमो सुतोमत्रे परिषिच्यते प्रिय इन्द्राय वायवे वायवायाहि वीतये जुषाणो हव्यदातये पिबा सुतस्यान्धसो अभिप्रयाः इन्द्रश्च वायवेषाम् सुतानाम् पीतिमर्हथः ताञ्जुषेथामरेपसामभिप्रयाः सुता इन्द्राय वायवे सोमासो दध्याशिरः निम्नन्नयन्ति सिन्धवोऽभिप्रयाः सजोर्विश्वेभिर्देवेभिरश्विभ्यामुषसा सजोः आयाह्यग्ने अत्रिवत्सुतेरण सजोर्मित्रावरुणाभ्याम् सजोः सोमेन विष्णुना आयाह्यग्ने अत्रिवत्सुतेरण सजोरादित्यैर्वसुभिः सजोरिन्द्रेण वाजुना आयाह्यग्ने अत्रिवत्सुतेरण स्वस्ति नो मिमीतामश्विना भगः स्वस्ति देव्यदितिरनर्वणाः स्वस्ति पूषा असुरो दधातु नः स्वस्ति द्यावा पृथिवीषु चेतुना स्वस्तये वायुमुपब्रवामहै सोमम् स्वस्ति भुवनस्य यस्पतिः बृहस्पतिम् सर्वगणम् स्वस्तये स्वस्तय आदित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवा अवन्तृभः स्वस्तये स्वस्ति नो रुद्रः पात्वम्भसः स्वस्ति मित्रावरुणा स्वस्ति पथ्ये रेवति स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृधि स्वस्ति पन्थामनुचरेम सूर्या चन्द्रमसा विव पुनर्ददताघ्नता जानता सङ्गमेमहि स्वस्त्ययनन्तार्क्ष्यमरिष्टनेमिम् महद्भूतम् वायसम् देवतानाम् असुरघ्नमिन्द्रसखम् समत्सु बृहद्यशो नावमिवारुहेम अम्भोमुजमाङ्गिरसङ्गयम् च स्वस्त्यात्रेयम् मनसा च तार्क्ष्यम् प्रयतपाडिः शरणम् प्रपद्ये स्वस्ति सम्बाधेष्मभयन्नो अस्तु प्रस्यावाश्वधृष्णुयार्चा मरुद्भिरक्वभिः ये अद्रोघमनुष्वथम् श्रवो मदन्ति यज्ञियाः ते हि स्थिरस्य शवसः सखायः सन्ति धृष्णुया ते यामन्नाधृषद्विनस्मनाः पान्ति शश्वतः ते स्पन्द्रासो नो क्षणोति स्कन्दन्ति शर्वरीः मरुतामधामहो दिविक्षमा च मन्महे मरुत्सु बोधधीमहि स्तोमैः यज्ञम् च धृष्णुया विश्वे ये मानुषा युगापान्ति मर्त्यम् ऋषः अर्हन्तो ये सुदानवो नरो असामिषवसः प्रयज्ञै यज्ञियेभ्यो दिवो अर्चा मरुद्भ्याः आरुक्मैराजुधानरऋष्वारुष्टिरसृक्षत अन्वेनाङ्गः विद्युतो मरुतो जज्झतीरिव भानुरत्तत्मना दिवः ये वा वृथन्त पार्थिवाय उरावन्तरिक्षः वृजने एवा नदीनाम् सतस्थे एवा महो दिवः शर्धो मारुतमुच्छम् सत्यशवसगर्भसम् उतस्मते शुभे नरः प्रस्पन्दायुजतत्मना उतस्मते परुष्ण्यामूर्णामसतशुन्ध्यवाः उत पव्यारथा नामद्रिम् भिन्दन्त्योजसा आपथयो विपथयोऽन्तस्पथा अनुपथाः एतेभिर्मह्यन्नामभिर्यज्ञम् विष्टार ओहते अथा नरोऽन्यो हते धानियुत ओहते अथा पारावता इति चित्रारूपाणि दर्श्या छन्दस्तुभः कुभन्यव उत्समाकीर्णो नृतुः ते मे केचिन्नतायव ऊमा आसन् दृशिक्विषे यऋष्वारुष्टिविद्युतः कवयः सन्ति वेधसाः तमृषे मारुतम् गणम् नमस्या रमया गिरा अच्छऋषे मारुतम् गणम् दानामित्रम् न योषणाः दिवो वा धृष्णभवोजसा स्तुताधिभिरिषण्यत नो मन्वान एषाम् देवाङ्गच्छानभक्षणाः दानासचेतसूरिभिर्यामश्रुतेभिरञ्जिभिः प्रजे मे बन्धेशेगाम् वोचन्त सूरयः पृश्निम् वोचन्त मातरम्
अथा पितरमिष्मिणम् रुद्रम् वोचन्द्रशिक्वसः सप्तमे सप्तशाकिन एकमेका शता ददुः यमुनायामधिश्रुतमुद्राधो गव्यम् नृजे निराधो अश्व्यम् नृजे को वेददानमेषाम् को वा पुरा सुम्नेष्वा समरुताम् यद्युयुज्ये किलास्याः ऐतान् रथेषु तस्थुषः कः शुश्रावकथाययुः कस्मै सस्रुः सुदासे अन्वापय इलाभिर्वृष्टयः सह तेम आहुर्य आययुरुपद्युभिर्विभिर्मदे नरो मर्या अरेपस इमान् पश्यन्नितिष्टुहि ये अञ्जिषु ये वाशीषु स्वभानवस्रक्षुरुक्मेषु खादिषु श्रायारथेषु धन्वसु युष्माकम् स्मारथाङ्गनुमुदे दधे मरुतो जीरदानवः वृष्टेद्यावो यतेरिव आयन्नरः सुदानवो ददाशुषे दिवः कोशमचुच्यवुः विपर्जन्यम् सृजन्ति रोदसे अनुधन्वनायन्ति वृष्टयाः तदृदानाः सिन्धवः क्षोदसारदः प्रससृद्धेन वो यथा स्यन्ना अश्वा इवाध्वनो विमोचने वियद्वर्तन्त एन्याः आयातमरुतो जलान्तरिक्षायमादुता मावस्थातपरावताः मा वो रसानितभाकुभाकृमुर्मावः सिन्धुर्निरीरमत् मा वः परिष्ठात्सरयुः पुरीषिण्यस्मे इत्सुम्नमस्तु वः तम् वः शर्धम् रथानाम् त्वेषम् गणम् मारुतन्नव्यसेनाम् अनुप्रयन्ति वृष्टयाः शर्धम् शर्धम् व एषाम् रातम् रातम् गणम् गणम् सुषस्तिभिः अनुक्रामे मधीतिभिः कस्मा अद्य सुजाताय रातहव्याय प्रययुः एनायामेन मरुताः येन तोकायतनयाय धान्या अम्बीजम् वहध्वे अक्षितम् अस्मभ्यम् तद्धत्तनयद्व ईमहे राधो विश्वायुसौभगम् अतीयामनिदस्तिरस्वस्तिभिर्हित्वा वद्यमरातेः वृष्ट्वेशंयोराप उस्रिहे षजम् स्याममरुतः सह सुदेवः समहासति सुवीरो नरो मरुतः समर्त्याः यन्त्रायध्वे स्यामते स्तुहि भोजान् स्तुमतो अस्य यामनिरणङ्गावो नयवसे यतः पूर्वाम् इव सखीम् गृणुह्वय गिरागृणीः कामिनाः प्रसद्धाय मारुताय स्वभानव इमाम् वाचमनजा पर्वतच्युते घर्मस्तुभे दिव आपृष्ठयज्वने द्युम्नः श्रवसे महि नृम्नमर्चता प्रवो मरुतस्तविषा उदन्यवो पयो वृतो अश्वयुधः परिज्रयः संविद्युता दधति वाशति त्रितस्वरन्त्यापोपना परिज्रयः विद्युन्महसो नरो अश्मदिद्यवो वा तत्पिशो मरुतः पर्वतच्युताः अब्दया चिन्मुहुराह्रादुनिवृतस्तनयदमारभसा उदोजसः या अक्तोऽन्द्रुद्राव्यः निशिक्वसोऽव्या अन्तरिक्षम् विरजांसि दूतयः वियदज्राम् अजथनाव एयथा विदुर्गाणि मरुतो नाहरिष्यथ तद्वीर्यम् वो मरुतो महित्वनम् दीर्घम् तथा न सूर्यो न योजनम् एतानयामे अगृभीतशोचिषो नश्वदायन्ययातना गिरिम् अभ्रादिशब्दो मरुतो यदर्णसम्मोषथा वृक्षम् कपनेव वेधसः अधस्मानो अरमतिम् सजोषसश्चक्षुरि वयन्तमनुनेषथा सुगम् न सजीयते मरुतो न हन्यते न स्रेधति न व्यथते न रिष्यति नास्य राज उपदस्यन्ति नोतय ऋषिम् वायम् राजानम् वासुषोदथा नियुत्वन्तोऽग्रामजितो यथा नरोर्यमणो न मरुतः कबन्धिनाः पिन्वन्त्युत्संयदिनासो अस्वरन्युन्दन्ति पृथिवीम् मध्वो अन्धसा प्रवत्पतीयम् पृथिवी मरुद्भ्यः प्रवत्पती द्यौर्भवति प्रयद्भ्याः प्रवत्पतेः पथ्याः अन्तरिक्ष्याः प्रवत्पन्तः पर्वता जीरदानवः यन्मरुतः सभरसः स्वर्णरः सूर्य उदिते मदथा दिवो नरः नवोऽश्वाश्रथयन्ताः सिस्रतः सद्यो अस्याध्वनः पारमश्नुथ अंसेषु वरिष्टयः पत्सुखादयो वक्षस्सु रुक्मा मरुतो रथे शुभाः अग्निभ्राजसो विद्युतो गभस्त्योः क्षिप्राः शीर्षसु वितता हिरण्ययीः तन्नागमर्यो अगृभीतशोचिषम् वृषत्पिप्पलम् मरुतो विधोऽनुथ
समच्यन्तवृजनातित्विषन्त यत्स्वरन्ति घोषम् विततमृतायमाः युष्मादत्तस्य मरुतो विचेतसो राजस्यामरथ्यो वयस्वतः नयो युच्छति दिश्यो यथा दिवो स्मेरारन्तमरुतः सहस्रिणम् यूयम् रजिम् मरुतस्पार्हवेरम् यूयमृषिमवथसामविप्रम् यूयमर्वन्तम् भरताय वाजम् यूयम् धत्थराजानम् सृष्टिमन्तम् तद्वोजामिद्रविणम् सद्य ऊतयोजेनास्वा अर्णततनामृङ्ग्रभि इदम् सुमे मरुतो हर्यतावचो यस्य तरे मतरसा शतम् हिमाः प्रयज्यवो मरुतो भ्राजदृष्टयो बृहद्वयो दधिरे रुक्मवक्षसः ईयन्ते अश्वैः सृजमे विराशुभिः शुभैः यातामनुरथा अवृत्सत स्वयम् दधिद्वेतविषीयथा विदबृहन्महान्त उर्विया विराजथ उतान्तरिक्षम् अविरेभ्योजसा शुभैः यातामनुरथा अवृत्सत साकम् जाताः सुभ्वः साकमुक्षिता श्रिये चिता प्रतरम् वा वृधुर्नराः विरोकिणः सूर्यस्येव रश्मयः शुभैः यातामनुरथा अवृत्सत आभूषेण्यम् वो मरुतो महित्पदन्ति द्रक्षेण्यम् सूर्यस्येव दक्षिणम् उतो अस्मान् अमृतत्वे दधात न शुभैः यातामनुरथा अवृत्सत उदीरयथा मरुतः समुद्रतो योऽयम् वृष्टिम् वर्षयथा पुरेषिणः नवोदस्रा उपदस्यन्ति तेन वः शुभैः यातामनुरथा अवृत्सत यदश्वान्धूषु वृषतेरयुग्ध्वम् हिरण्ययान् प्रत्यत्काम् अमुग्ध्वम् विश्वा इति स्पृधो मरुतो व्यस्यथ शुभैः यातामनुरथा अवृत्सत न पर्वता न नद्यो वरन्तवो यत्राचिध्वम् मरुतो गच्छथेतु तत् उतद्या वा पृथिवीयाथना परिशुभैः यातामनुरथा अवृत्सत यत्पूर्व्यम् मरुतो यच्च नूतनम् यदुद्यते वसवो यच्च शस्यते विश्वस्य तस्य भवथा न वेदसः शुभैः यातामनुरथा अवृत्सत मृडतनो मरुतो मावधिष्ठनास्मभ्यम् शर्म बहुलम् वियन्तन अधिस्तोत्रस्य सख्यस्य गातन शुभैः यातामनुरथा अवृत्सत यूयमस्मान्नयतवस्यो अच्छानिरम् हरिभ्यो मरुतो गृणानाः युषद्भन्नो हव्यदाति यदत्राभयम् स्यामपतयोरयीणा अग्ने शर्धम् तमागणम् पिष्टम् ऋक्मेभिरञ्जिभिः विशो अद्य मरुतामवह्वये दिवश्चिद्रोचनादधि यथा चिन्मन्यसे हृदाददिन्मे जग्मुराशसाः ये तेनेदिष्ठम् हवनान्यागमन्तान् वर्धभीमसन्दृशः वीढुष्मदेव पृथिवी पराहता मदन्तेत्यस्मदा वृक्षो नवो मरुतश्चिमेवाङ्गमो दुध्रो गौरिमभीमयोः निये ऋणन्त्योजसा वृथा गावो न दुर्धुराः अश्मानञ्चित्स्वर्या पर्वतम् गिरिम् प्रत्यावयन्ति यामभिः उत्तिष्ठ नूनमेषाम् सोमैः समुक्षितानाम् मरुताम् पुरुतमपूर्व्यङ्गवाम् सर्गमिवह्वये युङ्घम् ह्यरुषेरथे युङ्घम् रथेषु रोहिताः युङ्घम् हरे अजिराधुरिवोढवे वहिष्ठाधुरिवोढवे उतस्य वाज्यरुषस्तु विश्वनिरिहस्मधायिदर्शतः मा वो यामेषु मरुतश्चिरङ्करत्प्रतम् रथेषु चोदत रथन्नु मारुतम् वयम् श्रवस्युमाहुवामहे आयस्मिन् तस्थौ सुरणानि बिभ्रति स चामरुत्सुरोदसी तम् वः शर्धम् रथे शुभम् तेषम् वनस्युमाहुवे यस्मिन् सुजाता सुभगा महीयते स चामरुत्सु मीढुषे आरुद्रास इन्द्रवन्तः सजोषसो हिरण्यरथाः सुविताय गन्तन इयम् वो अस्मत्प्रतिहर्यते मतिस्तृष्णतेन दिव उत्सा उदन्यवे वाशीमन्तरिष्टिमन्तो मनीषिणः सुधन्वा न इषुमन्तो निषङ्गिणाः स्वश्वास्थसुरथाः पृश्निमातरस्वायुधा मरुतो याथनाशुभम् थोरुथद्याम् पर्वतान् दाशुषेव सुनिभो वनादिहते यामनोभिया कोपयथ पृथिवीम् वृष्णिमातरः शुभे यदुग्राः पृषतीरयुग्धम् वातत्विषो मरुतो वर्षनिर्णिजो यमा इव सुसदृशः सुपेशसः
पिशङ्गाश्वा अरुणाश्वा अरेपसः पत्पक्षसो महिनाद्यौरिवोरवाः पुरुद्रप्सा अञ्जिमन्तः सुदानवस्क्वेषसन्दृशो अनमभ्रराधसः सुजातासो जनुषा रुक्मवक्षसो दिवो अर्का अमृतन्नाम भेदिरे दृष्टयो वो मरुतो अंसयो रथिसः ओजो बाह्वोर्गोवनम् हितम् द्रम्णाशीर्षस्वायुधारथेषु वो विश्वावश्रीरथितनूषु पिपिषे वो मदश्वा भद्रथवत्सुवीरम् चन्द्रभद्राधो मरुतो ददानः प्रशस्तिन्नः कृणुतरुद्रियासो भक्षीयवो वसो दैव्यस्य हयेन रो मरुतो मृळता नस्तुवे मघासो अमृता ऋतज्ञाः सत्यश्रुतः कवयो युवानो बृहद्गिरयो बृहदुक्षमाणाः तमु नोऽनन्तविषेमन्तमेषाम् स्तुषे गणम् मारुतन्नव्यसीनाम् य आश्वश्वा अमवद्वहन्त उते शिरे अमृतस्य स्वराजाः त्वेषम् गणम् तव सङ्घादिहस्तन्धुनिव्रतम् मायिनन्दातिवारम् मयो भुवो ये अमितामहित्वा वन्दस्व विप्रतु विराधसो नृन् आवो यन्तोदवाहासो अद्य वृष्टिञ्ये विश्वे मरुतो जुनन्ते अयं यो अद्यर्मरुतः समिद्ध एतञ्जुषद्भम् कवयो युवानः योऽयम् राजा नविर्यञ्जनाय बिभ्वतष्टञ्जन यथा यजत्राः युष्मदेति मुष्टिहा बाहुजोतो युष्मत्सदश्वो मरुतः सुवीराः अरा इवेदचरमा अहे एव प्रजायन्ते अटवामहोभिः कृष्णे पुत्रा उपमासोरभिष्ठा स्वया मत्या मरुतः सम्मिमीषुः यत्प्रायासिष्टपृषतेभिरश्वैर्वीळुपविभिर्मरुतो रथेभिः क्षोदन्त आपोरिणते वनान्यवो श्रियो वृषभः क्रन्दतुद्यौः प्रतिष्ठयामन् पृथिवीति तेषाम् भर्ते गर्भम् स्वमिच्छवोधुः पातान् ह्यश्वान् धुर्यायुजुज्रे वर्षम् स्वेदम् चक्रिरे रुद्रियासः हयेन रो मरुतो मृळता नस्तुवे मघासो अमृता ऋतज्ञाः सत्यश्रुतः कवयो युवानो बृहद्गिरयो बृहदुक्षमाणाः प्रवस्पणक्रन्तु सुविनाय दापनेर्चादिवे प्रपृथिव्या ऋतम्भरे उक्षन्ते अश्वान्तरुषन्त आरजो नुस्वम् भानुम् श्रथयन्ते अर्णवैः अमादेशाम् भियसा भूमिरेजति नौर्नपूर्णाक्षरतिम् यथिर्यति दूरे दृशो ये चितयन्त एमभिरन्तर्महे विदथे येतिरे नराः गवामिव श्रियसे शृङ्गमुत्तमम् सूर्यो न चक्षुरजसो विसर्जने अत्या इव शुभ्वा अश्चारवस्थनमर्या इव श्रियसे चेतथा नरः को वो महान्ति महतामुदश्नवत्कस्काव्या मरुतः को हवंस्या योऽयम् भूमिम् किरणन्मरे यथ प्रयद्भरद्भे सुविताय दामने अश्वा इवेदरुषासः सबन्धवः शूरा इव प्रयुधः प्रोतयुयुधुः मर्या इव सुवृतो वावृधुर्नरः सूर्यस्य चक्षुः प्रमिनन्ति वृष्टिभिः ते अज्येष्ठा अकनिष्ठा स उद्भिदो मध्यमासो महसा विवाहृधुः सुजातासो जनुषा वृष्णिमातरो दिवो मर्या नो अच्छा आजिगातन वयो न ये श्रेणीः पौतुरोजसान्तान् दिवो बृहतः सानुनस्पदे अश्वास एषामुभये यथा विदुः प्रपर्वतस्य न भनोङ्ग्रजुच्यवुः मिमातुद्यौरतिर्वीतये नः सन्दानुचित्रा उषसो यतन्ताम् आचुच्यवुर्दिव्यम् कोशमेतर्षे रुद्रस्य मरुतो गृणानाः ईळे अग्निम् स्वसन्नमोभिरिह प्रसत्तो विचयत्कृतन्नाः रथैरिव प्रभरे वाजयद्भिः प्रदक्षिणिन्मरुताम् स्तोमवृद्ध्याम् आयेतस्थुः पृषतेषु श्रुतासु सुखेषु रुद्रा मरुतो रथेषु वनाचिदुग्रादिहते निवोभिया पृथिवी चिद्रेजते पर्वतश्चित् पर्वतश्चिन्महि वृद्धो विभाय दिवश्चित्सानुरेजतस्वनेवाः यत्क्रीडथमरुतवृष्टिमन्त आप इव सध्रियम् चोधवद्भे परा इवेद्रैः बतासो हिरण्यैरभिस्वदाभिस्तन्वः पिपिश्रे श्रिये श्रेयांसस्तवसो रथेषु सत्रामहांसि चक्रिरे तनूषु
अज्येष्ठासो अकनिष्ठास एते सम्भ्रातरो वा वृथुः सौभगाय युवा पिता स्वपाः रुद्र एषाम् सुदुघा वृष्णिः सुदिनाः मरुद्भ्याः यदुत्तमे मरुतो मध्यमे वा यद्वावमे सुभगासो दिविष्ठ अतो नो रुद्र उत वान्वा अस्याग्ने वित्ताद्धविषो यद्यजाम अग्निश्च यन्मरुतो विश्ववेदसो दिवो वहध्व उत्तरादधिष्णुभिः ते मन्दसानाधुनजोरिषादसो वामन्धत्त यजमानाय सुन्वते अग्ने मरुद्भिः शुभयद्भिरक्मभिः सोमम् पिबमन्दसानो गणश्रिभिः पावकेभिर्विश्वमिन्वेभिराजुभिर्वैश्वानरप्रतिभा केतुना सजोः केष्ठानरश्रेष्ठतमाय एक आयया परमस्याः परावताः क्वा अवोश्वाः क्वा आभीषवः कथंसे एककथायया पृष्ठे सदो न सौर्यमाः जघने चोदयेषाम् विसक्था निररो यमुः पुत्रकृथेन जनयः परावीरास एतनमर्यासो भद्रजानयः अग्नितपो यथा सथ सनत्साश्व्यम् पशुमुतगव्यम् शतावयम् श्यावाश्वस्तुताययादोर्वीरायोपबर्बृहत् उत त्वा स्त्रीशशीयसि पुंसो भवति वस्यसि अदेवत्रादराधसाः वियाजानाति जसुरिम् वितृष्यन्तम् विकाविनम् देवत्रा कृणुते मनाः उत घानेमो अस्तुतः पुमाङ्गिति ब्रुवे पणिः स वैरदेय इत्समः उत मेरपद्युपतिर्ममन्दुषे प्रतिश्यावायवर्तनिम् विरोहिता पुरमीढ्लायजेम दुर्विप्राय दीर्घयशसे यो मे धेनूनाम् शतम् वैददश्विर्यथा दधत् तरन्त इव मह्मनाः य एम् वहन्त आशुभिः पिबन्तो मधिरम् मधु अत्र श्रवांसि दधिरे येषाम् श्रियाधिरोदसे बिभ्राजन्ते रथेष्वा दिवि रुक्म इवोपरि युवासमारुतो गणस्त्वेष रथो अनेद्यः शुभय्या वा प्रतिष्कुतः को वेदनूनमेषाम् यत्रामदन्ति दूतयः ऋतजाता अरेपसाः योऽयम् वर्तम् विपन्यवः प्रणेतार इत्थाधिया श्रोतारो यामभूतिषु तेनो वसो निकाम्याः पुरुश्चन्द्रारिषादसः आयज्ञियासो वृत्तन एतम् मे स्तोममूर्म्येदार्भ्याय परावः गिरो देवि रथेरिव उत मे वोचतादिति सुतसो मे रथवीतौ न कामो अपवेति मे एष क्षेति रथवीतिर्मघवा गोमतीरनो पर्वतेष्वपश्रितः ऋतेन ऋतमपि हितम् ध्रुवम् वाम् सूर्यस्य यत्र विमुचन्त्यश्वान् दशशतासातस्त्वस्तदेकम् देवानाम् श्रेष्ठम् वपुषामपश्यम् तत्सुवाम् मित्रावरुणामहित्वमीर्मातस्थुषीरहभिर्दुदुह्रे विश्वाः पिन्वथस्वसरस्य धेना अनुवामेकः पविरामवर्त अधारयतम् पृथिवीमुतद्याम् मित्रराजानावरुणामहोभिः वर्धयतमोषधीः पिन्वतङ्गा अपवृष्टिम् सृजतम् जीरदानु आवामश्वाः सुयुजो वहन्तु यतरश्मय उपयन्तर्वाग् घृतस्य निर्णिगनुवर्तते वामुपसिन्धवः प्रतिविक्षरन्ति अनुश्रुता ममतिम् वर्धदुर्वीम् बर्हिरिवयजुषा रक्षमाणा नमस्वन्ता धृतदक्षाधिकर्ते मित्रासाथे वरुणेणास्वन्तः अक्रविहस्ता सुकृते परस्पायन्त्रासाथे वरुणेणास्वन्तः राजानाक्षत्रमहृणीयमाना सहस्रस्थूणम् बिभृतः सहद्वौ हिरण्यनिर्णिगयो अस्य स्थूणा विभ्राजते दिव्या अश्वाजनीव भद्रे क्षेत्रे निमितातिल्विलेवासने ममध्वो अधिगर्त्यस्य हिरण्यरूपमुषसो व्युष्टावयस्थूणमुदिता सूर्यस्य आरोहतो वरुणमित्रकर्तमतश्चक्षाते अदितिन्दितिम् च यद्ब्रह्मिष्ठन्नातिविधे सुदानो अच्छिद्रम् शर्म भुवनस्य गोपा तेन नो मित्रावरुणावविष्टम् सिषा सन्तो जिगीवांसस्याम इति चतुर्थाष्टके तृतीयोऽध्यायः।